यः पठेत् शृणुयाद्भक्त्या त्रिकालं साधकः पुमान्। सर्वविद्यानिधिः साक्षात् स एव भवति ध्रुवम्। लभते सम्पदः सर्वाः पुत्रपौत्रादिसंयुताः। मूकोऽपि सर्वविद्यासु चतुर्मुखैवापरः भूत्वा प्राप्नोति सान्निध्यम् अन्ते धातुर्मुनीश्वर। सर्वमन्त्रमयं सर्वविद्यामानफलप्रदं महाकवित्वदं पुंसां महासिद्धिप्रदायकम्। कस्मैचित् न प्रदातव्यं प्राणैः कण्ठगतैरपि महारहस्यं सततं वाणी नामसहस्रकं। सुसिद्धमस्मदादीनां स्तोत्रं ते समुदीरितम्।